येनाक्षरसमन्वयम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। जातेः इति पर्यन्तं वयं दृष्टवन्तः। तत्र वयम् एतदपि उक्तवन्तः तत्र किं लुबर्थस्य विशेषणानामपि तद्वत् लिङ्गवचने स्तः जातिं वर्जयित्वा इति तत्र उक्तं। तत्र यत्र जातिवाचकत्वं तत्र भवति, यत्र जातिवाचकत्वं भवति तत्र तु अयं नियमः नास्ति। तत्र एकनिमेषः, तत्र अयं नियमः नास्ति इत्यर्थः। तत्र उदाहरणं दत्तं, प्रत्युदाहरणं दत्तं पाञ्चालाः जनपदः इति तत्र जातिवाचकत्वम् अस्ति। तद् पाञ्चालाः जनपदः गोदो ग्रामः इति प्रत्युदाहरणद्वयं दत्तं। तस्य आशयः एवमस्ति, तत्र प्रत्युदाहरणे अजातेः इति तत्र जातिवाचकत्वम् अस्ति इत्यर्थः। पाञ्चालाः जनपदः इति जात्यर्थे प्रयुक्तः तत्र, तेन कारणेन तत्र अयं नियमः नास्ति। तर्हि पश्यतु, तत्र पाञ्चालाः इति बहुवचनं भवति, अनन्तरं जनपदः इति एकवचनं। तत्र एवं युक्तव्यक्तिवचने इति एतस्य विशेषणानां तेषामिव नास्ति। तत्र प्रत्युदाहरणं तदस्ति। एकनिमेषः, 1300। अस्तु, तर्हि तावदेव तत्र अस्ति। अन्यत् किमपि तत्र वक्तव्यं नास्ति। विशेषणानां च अजादेः, लुपर्थस्य विशेषणानामपि तद्वत् लिङ्गवचने स्तः जातिं वर्जयित्वा इति तत्र उक्तं। तस्मिन् सन्दर्भे भवतां तद्धितप्रकरणे अद्य स्वाति किञ्चित् एवं कृतवती अस्ति। भवन्तः तत् पश्यन्तु। स्वाति किं कृतवती, तत्र सूत्रान्तर्गतवार्तिकाणां विषये एका पट्टिका सा कृत्वा प्रेषितवती अस्ति। तद्धितप्रकरणम् इति अस्माकं वाट्सप् ग्रूप् मध्ये तदस्ति। अनन्तरम् अहमपि तत्र तद्धितविषयकप्रत्ययानां विषये किञ्चित् स्थापितवान् अस्मि। तद् भवन्तः द्रष्टुं शक्नुवन्ति। अस्तु, पञ्चालाः जनपदः, अनन्तरं गोदौ ग्रामः। इदानीम् अत्र वार्तिकम् आगतमिति मम स्मरणम् आगतं। तत् हरीतक्यादिषु व्यक्तिः इति एकं वार्तिकम्। कुत्र एवमपि भवति, सर्वत्र व्यक्तिवत् युक्तिवत् व्यक्तिवचने इति तथा नास्ति। कुत्रचित् तत्र केवलं व्यक्ति अर्थात् लिङ्गं स्वीकरोति, कुत्रचित् केवलं वचनं भवति इति अपि अस्ति। तदर्थमेव एतद् वार्तिकमस्ति। पूर्वं यदा वयं ज्ञातवन्तः, यदा युक्तिवत् व्यक्तिवचने इति तत्र वयं ज्ञातवन्तः। अर्थात् यदा एतस्य लोपानन्तरं लुप् लोपानन्तरं यदा प्रकृतिभूतः यः शब्दः भवति तदेव युक्तिवत्। युक्तिशब्दस्य अत्र प्रकृतिभूतः इति अर्थः अस्माभिः उक्तः। स्मरतु एकवारं, युक्तिवत् व्यक्तिवचने इति। युक्तिवत् इत्यस्य तस्य लुपि सति प्रकृतिवचने भवति इति। प्रकृतिभूतः शब्दः युक्तः इति। युक्तवत्, युक्तिवत् न युक्तवत्। युक्तवत् व्यक्तिवचनं, व्यक्ति इति लिङ्गं, वचनम् इति संख्या। एतद् वयं पूर्वमेव वयम् उक्तवन्तः। तर्हि अत्र एवमस्ति, हरीतक्यादिगणः। हरीतक्यादि शब्दानां गणः अस्ति। हरीतकी इति शब्दः। हरीतकी इत्यादि शब्दानां प्रयोगे किं भवति इति उक्तं। तत्र केवलं लिङ्गं प्रकृतिवत् भवति, वचनं न भवति। तदेव हरीतक्यादिषु व्यक्तिः इति। हरीतक्यादिषु व्यक्तिः इति।
वार्तिकमिदं लुपः लिङ्गं प्रकृतिवत् भवति लुपि लिङ्गं प्रकृतिवत् भवति न तु वचनम् इति शेषः लिङ्गं प्रकृतिवत् व्यक्ति व्यक्ति इत्युक्ते लिङ्गं तदेव तदेव हरीतक्यादिषु व्यक्तिः इति हरीतक्यादिगणपठितशब्देभ्यः लुपि लिङ्गं प्रकृतिवत् भवति न तु वचनम् इति वचनं न भवति तस्य उदाहरणं हरीतक्याः फलानि हरीतक्यः हरीतक्यः इति शब्दः तत्र हरीतक्यः इति मूलशब्दः अन्यप्रत्ययः भवति हरीतक्य अनुदात्तादेरन्य इति अन्यप्रत्ययः भवति अन्यप्रत्ययस्य हरीतक्यादिभ्यश्च इति सूत्रेण तत्र किं भवति हरीतक्यादिभ्यश्च इति विकारप्रत्ययस्य अन्यप्रत्ययस्य लुप् लोपः भवति लुप् लोपः भवति लुप् लोपः भवति तर्हि किं भवति हरी हरी हरीतकी इति भवति लुप् लोपः भवति तर्हि स्त्रीलिङ्ग एकवचने किं भवति पश्यतु अत्र प्रत्ययार्थेषु फलेषु प्रकृतिवत् स्त्रीलिङ्गमेव भवति न तु एकवचनम् इति भावः तत्र एकवचनं न भवति अत्र प्रत्ययार्थेषु फलेषु किं भवति प्रकृतिवत् स्त्रीलिङ्गमेव भवति स्त्रीलिङ्गं तु भवति एव परन्तु किं न भवति न तु एकवचनम् इति भावः अत्र वचनं वचने तथा नास्ति एकवचने तु न तु एकवचनम् इति हरीतक्याः फलमिति एकवचनमस्ति खलु हरीतक्याः फलमिति फलानि इति हरीतक्की इति तत्र तस्य षष्ठी एकवचनमस्ति हरीतक्याः इति षष्ठी एकवचनं भवति हरीतकी इत्यस्य षष्ठी एकवचने किं भवति हरीतक्याः हरीतक्याः इति भवति तर्हि हरीतकी इति शब्दः मूलशब्दः एकवचनं मूलशब्दः एकवचनं हरीतकी इति तस्मात् अन्यप्रत्ययस्य लुप् लोपः तर्हि हरीतकी इति भवति पूर्ववत् लिङ्गं हरीतकी इत्येव भवति स्त्रीलिङ्गे भवति परन्तु एकवचनं न भवति तत्र फलानि इत्यनुसारं बहुवचनं भवति तर्हि हरीतकी हरीतक्यौ हरीतक्यः इति बहुवचनं भवति इति विषयः तत्र एकवचनं न भवति तत्र बहुवचनं भवति तत्र नियमः नास्ति लिङ्गनियमः अस्ति हरीतकी इत्येव भवति नपुंसकलिङ्गं न भवति फलानि इति अस्ति खलु नपुंसकलिङ्गं न भवति फलानि इति अस्ति फलं नपुंसकलिङ्गम् अस्ति तथापि तत्र तथा न भवति प्रकृतिवत् भवति हरीतकी इत्येव भवति स्त्रीलिङ्गे एव भवति परन्तु वचनं न भवति प्रकृतिवत् तत्र तु तत्र विशेषणं तस्य विशेष्यमिव फलानि इव बहुवचने भवति हरीतक्यः इति भवति हरीतक्यः तर्हि हरीतक्याः फलानि किं भवति हरीतक्यः हरीतक्यानि इति न भवति हरीतकानि इत्यपि न भवति हरीतकानि इति न भवति लिङ्गं न भवति अनन्तरं किमस्ति एवम् उल्टा खलतिकादिषु वचनम् इति खलतिकादिषु वचनं खलतिका इति शब्दः इत्यादि शब्दाः खलतिक इति पर्वतस्य नाम अस्ति खलतिकस्य अदूरभवम् इत्यर्थे खलतिकं वनानि इति अस्ति खलतिकं वनानि तत्र खलतिकस्य किं भवति अदूरभव वनानि इत्यर्थे तत्र अदूरभवश्च इति सूत्रेण खलतिकशब्दात् अण् प्रत्ययः भवति
तत्र वर्णादिभ्यश्च इति सूत्रं भवति, तेन सूत्रम् अग्रे भविष्यति। इदानीं वर्णादिभ्यश्च इति सूत्रेण किं भवति, तत्र तस्य लुक् लोपः भवति, लुप् लोपः भवति। तर्हि खलतिकस्य तत्र किं भवति, खलतिकः पर्वतः, विवरणं पश्यामः। मनोरमा किं वदति इति पश्यामः। वर्णादिभ्यस्य इति लुप्, अत्र खलतिकशब्दस्य लुप्तप्रत्ययान्तस्य प्रकृतिवत् पुल्लिङ्गत्वं न भवति। अर्थात् तत्र शब्दः अस्ति खलतिकः इति पुल्लिङ्गशब्दः। खलतिकस्य अदूरभवम्, अदूरभवम् इत्यर्थे अण् प्रत्ययः भवति। खलतिकः इति पुल्लिङ्गशब्दः। खलतिकः नाम पर्वतः, तस्य अदूरभवानि वनानि इति विषयः। अदूरभवानि वनानि, खलतिकपर्वतस्य समीपे वर्तमानानि वनानि इत्यर्थे खलतिकशब्दः, खलतिकशब्दात् अण् प्रत्ययः, अण् प्रत्ययस्य लुक् लोपः, तर्हि खलतिकशब्दः भवति। प्रकृतिवत् युक्तवत् व्यक्तिवचने इति अस्ति। व्यक्ति अत्र वस्तुतः पुल्लिङ्गम् अस्ति, वचनम् एकवचनम् अस्ति, परन्तु अत्र वचनं भवति प्रकृतिवत्, लिङ्गं न भवति। लिङ्गं तु नपुंसकलिङ्गं भवति, वनम् इव। तत्र खलतिकं वनानि इति भवति। एते सर्वे प्रयोगाः आसन्। तदा आचार्यः एतान् प्रयोगान् स्वीकृत्य दर्शयति, एवमेवं प्रयोगः अस्ति। तर्हि तत्र पश्यतु, खलतिकस्य पर्वतस्य, तत् पुल्लिङ्गशब्दः इति दर्शयितुं पर्वतस्य इति उक्तं। खलतिकस्य पर्वतस्य, पर्वतः, खलतिकः पर्वतः, खलतिकस्य पर्वतस्य अदूरभवानि इत्यर्थे खलतिकं वनानि। वस्तुतः कथं भवितव्यं, युक्तवद् व्यक्तिवचने इति नियमः अस्ति चेत् खलतिकाः वनानि इति भवितव्यं, खलतिकाः भवानि वनानि इति भवितव्यम्। अर्थात् बहु पुल्लिङ्गे अपि भवितव्यं, एकवचनं पुल्लिङ्गं, सत्यं। खलतिकः, खलतिकः, खलतिकः वनानि इति भवितव्यं, तदा न भवति। खलतिकं वनानि इति भवति। अस्तु, वचनमस्ति एकवचनं, लिङ्गं नास्ति। लिङ्गं तु विशेषस्य अनुसारं जातम्। अग्रिमं वार्तिकं मनुष्यलुपि प्रतिषेधः, मनुष्यलुपि प्रतिषेधः इति वार्तिकम्। मनुष्यात्मके, मनुष्यलक्षणे, मनुष्यात्मके लुप्तप्रत्ययार्थे यानि विशेषणानि तेषां प्रकृतिवत् लिङ्गवचन प्रतिषेधः इत्यर्थः। मनुष्यात्मके, यदा मनुष्य संबंधी, मनुष्यात्मके लुप्तप्रत्ययार्थे, यदा लुप्तप्रत्ययः भवति तादृश स्थानेषु यानि विशेषणानि, तस्य यानि विशेषणानि भवन्ति तेषां प्रकृतिवत् लिङ्गवचन प्रतिषेधः इत्यर्थः। प्रकृतिवत् न भवति, प्रकृतिवत् लिङ्गवचनस्य प्रतिषेधः अस्ति इत्यर्थः। इत्युक्ते इतोपि तस्य किं वक्तव्यं, तस्य आशयः नाम किं, तस्य आशयः नाम यत्र मनुष्यलक्षणार्थक प्रत्ययः भवति, मनुष्यलक्षणार्थक प्रत्ययः यत्र भवति तस्य लुप्लोपः भवति। तदनन्तरं तत्र विशेषणवाची शब्दाः भवन्ति, तेषां लिङ्गं वचनं विशेषवाची शब्देन इव न भवति इत्यर्थः। विशेषण विशेषयोः तत्र समानलिङ्गं समानवचनं न भवति इत्यर्थः, भिन्नं भवति इत्यर्थः। उदाहरणेन तत् स्पष्टं करिष्यामि अहम्, उदाहरणेन स्पष्टं करिष्यामि। चञ्चा अभिरूप इति उदाहरणं, चञ्चा अभिरूप इति उदाहरणं। चञ्चा इति मनुष्यमूर्तिः अस्ति। चञ्चा इत्युक्ते यदा
वयम् एतत् कुर्मः न, रावणदहनम् इत्यादिकं कुर्मः खलु। रावणदहनम् इत्यादिकं कुर्मः चेत् तृणादिकम् उपयुज्य मनुष्याकारस्य निर्माणं करोति। तस्य नाम अस्ति चञ्चा। तदस्ति चञ्चा इति। यदा प्रतिकृतिः अस्ति तत्र इवे प्रतिकृतौ इति चञ्चा इति तृणमयी प्रतिमा अस्ति। तत्र पश्यतु, चञ्चा तृणमयी प्रतिमा, तृणमयी प्रतिमा तत्सदृशो मनुष्यः चञ्चा। इदानीं पश्यतु कथमस्ति। चञ्चा इति तृणमयी प्रतिमा, तत्सदृशः मनुष्यः चञ्चा। यदि दृष्ट्वा अयम् एवं निर्मितप्रतिमा इव दृश्यते कश्चन, केषाञ्चन मुखे विकाराः न भवन्ति, एवं मृतः इव तिष्ठति, तर्हि तादृशानां विषये वदति तत्सदृशः मनुष्यः चञ्चा। किमपि वा भवतु, तेषां मुखे कोऽपि भावभेदः एव न भवति, एक एव भावः भवति सर्वदा प्रतिमावत्, तर्हि ते चञ्चा। तत्सदृशः मनुष्यः चञ्चा इति लक्षणार्थे अस्ति। इवे प्रतिकृतौ इति, इवे प्रतिकृतौ इति, येषां मुखे कोऽपि भावभेदः एव नास्ति, सः चञ्चा। इवे प्रतिकृतौ इति अधिकारे तत्र कन् प्रत्ययान्तः शब्दः, तत्र लुप् मनुष्ये इति सूत्रेण तस्य लुप् लोपः भवति। तत्र कन् इति प्रत्ययः भवति, तत्र कन् प्रत्ययस्य लुप् लोपः भवति। अत्र लुप्तप्रत्ययान्तस्य चञ्चा शब्दस्य मनुष्ये वाच्ये प्रकृतिलिङ्गत्वं पश्यतु। चञ्चा शब्दस्य मनुष्ये वाच्ये प्रकृतिलिङ्गत्वम् इत्युक्ते चञ्चा इति, न तु तद्विशेषणस्य अभिरूपशब्दस्य इति भावः। चञ्चा इति स्त्रीलिङ्गे अस्ति, चञ्चा इति स्त्रीलिङ्गे अस्ति, प्रकृतिवत् युक्तवत्। चञ्चा इति युक्तवत् स्त्रीलिङ्गे अस्ति, चञ्चा एकवचनमस्ति। परन्तु अभिरूपः इति शब्दस्य तथा नास्ति, तत्र पुल्लिङ्गमस्ति, तत्र पुल्लिङ्गमस्ति। तदेव तत्र उक्तम्। अत्र लुप् प्रत्ययान्तस्य चञ्चा शब्दस्य मनुष्ये वाच्ये प्रकृतिलिङ्गत्वं, न तु तद्विशेषणस्य अभिरूपस्य शब्दस्य इति। तर्हि मनुष्यवाची शब्दः अस्ति, अभिरूपः मनुष्यः इति अस्ति, परन्तु तत्र तथापि स्त्रीलिङ्गशब्दः भवति इति अस्ति। तत्र अर्थात् वस्तुतः अभिरूपा इति न भवति, अथवा चञ्चः इत्यपि न भवति, तद् भिन्नं भिन्नं तिष्ठति। चञ्चा इत्येव प्रकृतिवत् भवति, तस्य विशेषणम् अभिरूपः इति विशेषणमस्ति, तत् पुल्लिङ्गे भवति। कारणं तत् मनुष्यविषयः अस्ति खलु अभिरूपः इति। अभिरूपः मनुष्याकारमूर्तिः इति, परन्तु चञ्चा इति शब्दः स्त्रीलिङ्गशब्दः, तेन कारणेन प्रकृति तद्वदेव तिष्ठति, तस्य विशेषणे भेदः न भवति इति। तर्हि तत्रापि एवमस्ति, तत्रापि एवं लुपन्त मनुष्यलक्षणे लुबर्थे विशेषणानां न इति वाक्यं। वार्तिकं नास्ति तद्, वार्तिकं मनुष्यलुपि प्रतिषेधः इति वार्तिकं, लुबर्थस्य तु भवति इत्यर्थः। चञ्चा अभिरूपः। अस्तु, वस्तुतः आचार्यः मध्ये पञ्चसूत्राणि आनीतवान्, अन्यथा विशेषणानां च अजादेः इति सूत्रं वस्तुतः लुपि युक्तवद् व्यक्तिवचने इति सूत्रस्य अनन्तरं वस्तुतः आवश्यकमासीत्, कारणं तत्सन्दर्भः विषयः एषः। लुपि युक्तवद् व्यक्तिवचने इति सूत्रात्तरं विशेषणानां च अजादेः इति सूत्रं करणीयमासीत्, परन्तु तत्र तदशिष्यं संज्ञाप्रमाणत्वाद् इति आचार्यः आरब्धवान्, पुनः तदशिष्यम् इति यद्यदस्ति तत्सर्वं तत्र आनीतवान्। तेन कारणेन पञ्चसूत्राणि तन्मध्ये विवरणात्मकसूत्राणि आगतानि, तानि सूत्राणि आगत्य पुनः तदनन्तरं पुनः प्रसङ्गं प्रति आगतवान्। अनन्तरम् इदानीं वयम् अत्र इदानीम् अग्रे गच्छामः।
वर्णादिभ्यश्च इति सूत्रम्। अग्रिमं सूत्रं वर्णादिभ्यश्च इति सूत्रम्। लुप् इति अनुवर्तते। लुप् विधायकं सूत्रम्। लुप् विधायकं सूत्रं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। वर्णादिभ्यः च इत्युक्ते किमस्ति? तत्र जनपदविषयः अत्र नास्ति। जनपदविषय अजनपदार्थम् आरम्भः इति उक्तम्। अत्र जनपदविषयः नास्ति। नगरं यदा वर्णादिगणपठितशब्देभ्यः किं भवति? वर्णा, शृङ्गी, शाल्मली, शुण्डी, शयाण्डी, पणी, ताम्रपर्णी इत्यादि बहवः शब्दाः सन्ति। वर्णादिभ्यश्च इति गणः, वर्णादिगणः। वर्णा इति नदी अस्ति इत्यपि उच्यते। वर्णा इति वृक्षविशेषः इत्यपि उच्यते। यदा वर्णा इति गङ्गायाः समीपे काचित् नदी अस्ति, वर्णा असि इति द्वयं मिलित्वा वाराणसी इति शब्दः। वर्णा इति काचित् नदी अस्ति इति उच्यते, वाराणसी इति। वर्णा नदी अस्ति, तत्र असि नदी इति नदीद्वयम् अस्ति इति कृत्वा वाराणसी इति प्रयोगः, नगरस्य नाम। परन्तु वर्णा इति अमरकोशे वनौषधिवर्गेऽपि वर्णा इति अस्ति, तत्रापि अस्ति वृक्षविशेषः। तर्हि वर्णादिगणपठितशब्देभ्यः अदूरभवश्च इति सूत्रेण यद् चातुरार्थिकप्रत्ययः भवति, तस्य अनेन सूत्रेण लुप् लोपः भवति। वर्णादिभ्यस्य चातुरार्थिकप्रत्ययः यः भवति, तस्य चातुरार्थिकप्रत्ययस्य किं भवति? अत्र लुप् लोपः भवति। वर्णादिगणपठितशब्देभ्यः तत्र पश्यतु, विशेषणस्य युक्तवद्भावप्रकरणम् इति युक्तवद्भावप्रकरणम्। युक्तवद्भावप्रकरणम् अत्र समाप्तम्। अतः प्रकृतमारभते इति। जनपदे लुप् इत्युत्तरमिदं सूत्रं वर्णादिभ्यः परस्य चातुरर्थिकप्रत्ययस्य लुप् स्यात् इत्यर्थः। सूत्रार्थः सम्यक् अस्ति। किमस्ति? वर्णादिभ्यः परस्य चातुरर्थिकप्रत्ययस्य लुप् स्यात् इति मनोरमायां। वस्तुतः एतत् तत्पूर्वमेव प्राप्तमस्ति खलु इति चेत् जनपदे लुप् इति, तर्हि तत्र उक्तं पूर्वेणैव सिद्धे किमर्थमिदमित्याह, अर्थात् जनपद इति अत्र नास्ति। तदर्थमेव एतस्य सूत्रस्य पुनः अन्यथा जनपदे लुप् इति प्राप्तं, लुप् पुनः किमर्थं वर्णादिभ्यश्च इति लुप् प्रत्ययस्य कृते अन्यत् सूत्रम् इति चेत् पूर्वेणैव सिद्धे किमर्थमिदं सूत्रम् इत्यतः आह अजनपदार्थमारम्भः। अत्र जनपदविषयः नास्ति। वर्णानामिति वर्णानाम नदी काश्याः उत्तरतः प्रसिद्धा। पश्यतु, वर्णानाम नदी काश्याः उत्तरतः प्रसिद्धा। अवयवाभिप्रायं पूजार्थं वा बहुवचनम् इति। वर्णाः इति बहुवचनम् आदरार्थे अथवा अवयवाभिप्रायम्, अर्थात् जलमस्ति खलु, आपः बहुवचनमस्ति। तेन कारणेन अवयवाभिप्रायं पूजार्थं वा बहुवचनं। तर्हि वर्णानाम् अदूरभवं नगरम् इति। वर्णायाः इत्यपि पर्याप्तं, वर्णायाः इति पर्याप्तमस्ति, परन्तु तत्र पूजार्थे बहुवचनमिति बालमनोरमाकारस्य कथनम्।
वर्णानामिति वर्णानाम् अधूरभवन् नगरं वर्णाः तर्हि वर्णशब्दात् अण् प्रत्ययः भवति वर्ण इति शब्दः अधूरभवश्च इति सूत्रेण चातुरर्थिकः अण् प्रत्ययः वर्णा अण् वर्णा अण् वर्णा अण् तस्य वर्णादिभ्यश्च इति अनेन सूत्रेण किं भवति लुप् लोपः भवति लुपि लुपि युक्तवत् व्यक्तिवचने इति तत्र स्त्रीलिंग बहुवचनं वर्णाः लुपि युक्तवत् व्यक्तिवचने पश्यतु तदेव अत्र उक्तम् अत्र लुप्तप्रत्ययान्तस्य वर्णाशब्दस्य नगरे वाच्ये